श्री गकार अष्टोत्तर श्रीगणपतिगकार अष्टोत्तरशतनामस्तोत्रम् ॐ गकाररूपो गम्भीजो गणेशो गणवन्दितः गणनीयो गणो गण्यो गणनातीत गणनातीतसद्गुणः गगनादिकसृद्गङ्गासुतो गङ्गासुतार्चितः गङ्गाधरप्रीतिकरो गविषेड्यो गदापः गदाधरनुतो गद्यपद्यात्मककवि गजास्यो गजलक्ष्मीवान् गजवाजिरतप्रदः गञ्जा गणोत्तमः गण्डदानाञ्चितो गन्ता गण्डोपलसमाकृतिः गगनव्यापको गम्यो गमानादिविवर्जितः गण्डदोषहरो गण्डभ्रमद्भ्रमरकुण्डलः गता गतज्ञो गतिदो गतं मृत्युर्गतोद्भवः गन्धप्रियो गन्धवाहो गन्धसिन्धुरवृन्दगः गन्धादिपूजितो गव्यभोक्ता गर्गादिसन्नुतः गरिष्ठो गरभिद्गर्वहरो गरलिभूषणः गविष्टो गर्जिता रावो गलत्कुष्टहरो गर्भप्रदो गर्भार्भरक्षकः गर्भाधारो गर्भवासे शिशुज्ञानप्रदायकः गरुत्मत्तुलजवनो गरुडध्वजवन्दितः गयोडितो गयाश्राद्धफलदश्च गयाकृतिः गदाधरावर्तारी च गन्धर्वनगरार्चितः गन्धर्वगानसन्तुष्टो गरुडाग्रजवन्दितः गणरात्रसमाराध्यर्हणस्तुतिसाम्यधिः गर्ताभनाभिर्गर्व्योतिदीर्घतुण्डो गभस्तिमान् गर्हिताचारदूरश्च गरुडो फलभूषितः गजारिविक्रमो गन्धमूषवाजीगतश्रमः गवेषणीयो गहनो गहनस्तमुनिस्तुतः गवयच्छिद्गण्डकविद्गह्वरापथवारणः गजदन्तायुधो गर्जद्रिपूज्ञो गजकर्णिकः गजचर्मामयच्छेत्ता गणाध्यक्षो गणार्चितः गणिकानर्तनप्रीतो गच्छन् गन्धफलिप्रियः गन्धकादिरसाधीशो गणकानन्ददायकः गरभादिजनुर्हर्ता गण्डकीगाहनोत्सुकः गण्डोषिकृतवा राशिः गरिमालघिमादिदः गवाक्षवत्सौधवासी गर् गर्भितो गर्भिणीनुतः गन्धमादनशैलाभो गण्डबेरुण्डविक्रमः गदितो गद्गदारावन् संस्तुतो गह्वरीपतिः गजेशायगरीयसे गद्यड्यो गतभिर्गदितागमः गर्हणीयगुणाभावो गङ्गाधिकशुचिप्रदः गणनातीतविद्याश्रीबलायुष्यादिदायकः एवं श्रीगणनाथस्य नाम्नामष्टोत्तरशतं पठनाच्छ्रवणात् पुंसां श्रेयः प्रेमप्रदायकम् पूजन्ते यः पठेन्नित्यं प्रीतः सन्तस्य विघ्नराट् यं यं कामयते कामं तं तं शीघ्रं प्रयच्छति दूर्वयाभ्यर्चयन् देवमेकविशन्ति वासरान् एकविंशतिवारं यो नित्यं स्तोत्रं पठेद्यदि तस्य प्रसन्नो सर्वान् कामान् प्रयच्छति इति श्रीगणपतिगकाराष्टोत्तरशतनामस्तोत्रम्